अथ एकोन त्रिंश सर्ग तथा गताम ताम व्यथिताम निंदिताम व्यपेत हर्षाम परिदीनमानसाम शुभाम निमित्तानि शुभानि भेजिरे नरम श्रिया दुष्टमिवोपजीविनः तस्या शुभम वाममराल पक्ष्मराजीवृतं कृष्ण विशाल शुक्लम प्रास्पन्दतैकं नयनं सुकेस्या मीनाहतं पद्ममिवाभिताम्रं भुजश्च चार्वञ्चितपेन वृत्तः परार्थ्यकालागरुचन्दनारहः अनुत्तमेनाध्युषितप्रियेण चिरेण वामः समवेपतासु गजेन्द्रहस्तप्रतिमश्च पेनः तयोर्द्वयोः संहतयोः सुजातः प्रस्पन्दमानः पुनरूरुरस्या रामं पुरस्तात् स्थितमाचिचक्षे शुभं पुनर्हेम समानवर्णम् एष द्रदोध्वस्तमिवामलाक्ष्याः वासस्थितायाः शिखराग्रदत्याः किञ्चित्परिश्रंसत चारुगात्र्याः एतैर्निमित्तैरपरैश्च शुभ्रूः सम्बोधिता प्रागपि साधुसिद्धैः वातातपक्लान्तमिव प्रणष्टम् वर्षेण बीजं प्रतिसंजहर्ष तस्याः पुनर्बिम्बफलाधरोष्ठम् स्वच्छिभ्रुकेशान्तमराळपक्ष्म वक्त्रम् बभासे शितशुक्लदंष्ट्रम् राहोर्मुखाच्चन्द्रयुव प्रमुक्तः सावीतशोका व्यपनीततन्द्री शान्तज्वरा हर्षविवृद्धसत्त्वा अशोभतार्यावदनेन शुक्ले सीतांशुना रात्रिरिवोदितेन। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुंदरकांडे एकोनत्रिंशः सर्गः।